శ్రీమతే రామానుజాయ నమః. అనేక పూర్వాచార్యర్ అనుగృహీతం పరాంగుశాష్టకం त्रैविध्यवृद्धजनमूर्धविभूषणं यत्सम्पच्च सात्विकजनस्य यदेव नित्यं यद्वा शरण्यमशरण्यजनस्य पुण्यं तत्संश्रयेम वकुलाभरणाङ्घ्रियुग्मम्. भक्ति प्रभाव भवतत्पुत भावबन्ध सन्दूक्षित प्रणयसार रसौघपूर्णः वेदार्थरत्ननिधिरच्युत दिव्यधाम जीयात् पराङ्कुशपयोधिरसीम भूमा. ऋषिं जुषामहे कृष्णतृष्णा तत्त्वमिवोदितं सहस्रशाखां योद्राक्षीद्रामिडीं ब्रह्मसंहिताम्. यद्गो सहस्रमपहन्ति तमांसि पुंसां नारायणो वसति यत्र सशङ्खचक्रः यन्मण्डलं श्रुतिगतं प्रणमन्ति विप्राः तस्मै नमो वकुलभूषणभास्कराय. पत्युश्रियप्रसादेन प्राप्तसार्वज्ञसम्पदं प्रपन्नजनकूटस्थं प्रपद्ये श्रीपराङ्कुशम्. षटकोपमुनिं वन्दे षटानां बुद्धिदूषकम् अज्ञानां ज्ञानजनकं तिन्त्रिणीमूलसंशयम्. वकुलाभरणं वन्दे जगदाभरणं मुनिं यश्रुतेरुत्तरं भागं चक्रे द्राविडभाषया. नमज्जनस्य चित्तभित्तिभक्तिचित्रतूलिका भवाहि वीर्यभञ्जने नरेन्द्रमन्त्रयन्त्रणा प्रपन्नलोककैरवप्रसन्नचारुचन्द्रिका शठारिहस्तमुद्रिका हठातु नोतु मे तमः. वकुलालङ्कृतं श्रीमच्छडकोपपदद्वयम् अस्मत्कुलधनं भोग्यम् अस्तु मे मूर्ध्निभूषणम्. वकुलालङ्कृतं श्रीमच्छटकोपपदद्वयम् अस्मत्कुलधनं भोग्यम् अस्तु मे मूर्ध्निभूषणम्.